नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी कुवैत् अन्ताराष्ट्र विमानपत्तने प्रमुखाः विमानयात्रासङ्घाः सेवनं स्थगितं करिष्यतीति वार्ता लाभकरं न अस्तीति कारणम् उक्त्वा एव ब्रिटिश एयरवेज जर्मन लुफ्तान्सा थाई एयरवेज सिंगापुर एयरवेज प्रभृतयः 14 अन्ताराष्ट्रविमानसङ्घाः एव प्रवर्तनं स्थगितुं निश्चिताय। UAE राष्ट्रेषु फेसबुक लिंक्ड इन व्हाट्सएप इंस्टाग्राम प्रभृतिषु समूहमाध्यमद्वारा कर्मसम्बन्धीन् परस्यानि दत्त्वा उद्योगार्थीन् वञ्चयितुं बहवः व्याजसङ्घाः व्यक्तयश्च सन्तीति UAE डिजिटल सुरक्षा संघस्य मेधावी मेजर सल आयद षण्डी न्यवेदयत्। अनुभव परिचयं योग्यतां विनापि उन्नतवेतनसौकर्याणि वाग्दानं दत्त्वा व्याजवित्तालयखाताद्वारा एतदर्थं धनसमाहरणं च कुर्वन्ति। येषु विषयेषु उद्योगार्थिनः जाग्रतां पालयेयुः इति सः वार्तासम्मेलने प्रस्तावयामास। धन्यवादः।